इन्द्रश्चाग्निश्चराष्टम् धारयताम् द्रवमु पर्वदैवाविचलिः इन्द्रेन्द्रे दृष्टाः विघराष्टमुदरय अमृतप्रधन्यतः अदर्वयन्तु छत्रवः इन्द्रेन्द्रः दृष्टाः देवीम् वजमदनयन्त देवाः ताम् विश्वरूपा पशवो मदन्ति श्यामो मन्त्रेषु मूर्जन्तुः देवो वाहस्मानुपकृतैकोः सुमुहूर्तोऽस्तिजगृह्णन्तो सुमुहूर्तोऽस्तो सुप्रदक्षितमस्तो हृदयास्महव्येर्मनसो वसद्य मित्रम् देवमित्रतेजन्नमस्तु अनुराधाविशा वर्जयन्तः शतम् जीवेम सर्वस्य वीराः मूलेषु पार्वती चैव गन्धो चैव सरस्वतीः अग्निर्जर्वतीर्थानि पवित्रस्यादिदेवताः पकारम् पावनादम् स्यात् विकारस्य मूलत्रयोः ऋकारकाकर्मशुद्ध्यर्थम् पवित्रस्सतलक्षणम् यदा इन्द्रस्य वज्रम् स्यात् यदा शूलम् भरद्यताः यदा विष्णुश्च चक्रम् स्यात् आचार्यस्य पवित्रम् आचार्यशिवमन्त्रेण स्वल्पम् कृत्वा सुखम् प्रार्थ्य धवलरुजिरभद्रम् सर्पयज्ञोपवीतम् अनलसहितगस्तम् अक्षमाला अभिरामम् स्फुरितगणकवीनाः कुञ्जिरम् वननेत्रम् गिरिवरशिखरस्थम् दक्षिणामूर्तिदेवम् शुक्लाम्बरधरम् श्रीवर्णम् दतर्मजम् सर्ववदनम् ध्यायेत् सर्वविघ्नोपदान्तये शम्भुजया प्राणानायम्या मदम् ब्रह्मा ब्रह्मवस्वराभवो ममोपार्थ समस्त धृतक्षेद्वारा श्रीपरमेश्वरप्रीत्यर्थम् तथैव लग्नम् शुचिनम् तथैव ताराबलम् चन्द्रबलम् तथैव विद्याफलम् दैवफलम् तथैव गौरीपतेते लक्ष्मीपतेते वाणीपतेते अङ्गुलिकम् स्मरामि अस्ये गरिष्ये मानस्ये कर्मणः गिरिविर्गणिष्ये श्यामागमहागणविन्दनस्त्रनासम् प्रोक्ष्य भोजेनावृत्य मध्ये ओम् गिरि अदास्थले नमः आनन्दादनाय नमः धर्मगन्ताय नमः ज्ञाननाराय नमः वैराग्यकेशराय नमः ऐश्वर्यकर्णिकाय नमः रत्नस्योपरि ओम् खम् गणपत्यासनाय नमः ओम् गम् गणपतिमूर्तये नमः गम् गणपतये नमः लम्बोदरम् श्यामनिपम् गणेशम् कुटारमक्षिशमूर्ध्वकराभ्य षडड्डुकम् दन्तमदकराभ्य वामेकराभ्य तदन्नमीटे लामूलम् विद्यादेहाय नमः नेत्रेभ्यो नमः गणानाः त्वा गणपतिम् वामहे कलिङ्करीनामस्रास्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणजगदाः शृण्वन्नोजविषीरसादम् नगागणपतिस्वामी महामूलिनावागणस्थापन सन्निधान सन्निरोधन दिग्घण्टनदेवो विशेषतः अङ्गुजमुद्राञ्च पदस्य वात्याजमुनानिकर्ततः नानाधिकचाराणि विताय आजम्बीयम् समर्प्य वस्त्र्या ब्रह्मवेदगन्धपुष्प अक्षरगणस्य पुष्पैर्यम्भूज्य सुमुखगणपतये नमः एकदन्तगणपतये नमः कपिलगणपतये नमः गजगर्णगणपतये नमः लम्बोदरगणपतये नमः विकटगणपतये नमः विघ्नराजगणपतये नमः विनायकगणपतये नमः धूमकेतुगणपतये नमः गणाध्यक्षगणपतये नमः बालचन्द्रगणपतये नमः वक्रतुण्डगणपतये नमः गजाननगणपतये नमः हेरम्बगणपतये नमः गगागणपतिस्वामिने नमः षोडशपत्र अर्चनारायण समर्पयामि कुलाम्बरधरम् विष्णुम् शशिवर्णम् रजरवजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपदान्तये ओम् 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 ममोपार्थ समस्त दुर्गक्षेद्वारा श्रीपरमेश्वरप्रीत्यर्थम् अकार उकार मकार ओंकार प्रणवाकार श्लोकस्य सृष्टि स्थिति संहार तिरोभाव अनुग्रह पंचकृतिकर्णपदस्य प्रोक्त पुण्यकाय श्री पुण्यावनिदृष्टे श्यामाकर्ण वर्णकुम्भेनासनासं प्रोक्ष्य सौजेनावृत्य मध्ये आधारसप्तते नमः अनन्दाजनाय नमः धर्मगन्ताय नमः ज्ञाननादाय नमः वैराग्यकेशराय नमः
ऐश्वर्यकर्णिकाय नमः रत्नशोभरे ओं वं वरुणाजनाय नमः ओं वं वरुणमुत्थले नमः वं वरुणाय नमः नागपाशधरं रत्नं रत्नोत्कटविग्रहं शशाम्यधवलं ध्यायेत् वरुणं मकरासनं वरुणनेत्राभ्याय नमः सिंहमेव स्मृति अध्यात्मगळिय त्वामश्वराजगे तत्त्वादामि ब्रह्मणा वन्दमान सदा सा पेमुनोर्मुलेन आवादन स्थापन सनिधान सनिरोधन विघ्नन्तनदेनु विशेषतः मकरमुत्रान्त प्रदर्श्य आद्याद्यमनार्घ्यं कृत्वा स्नानादिवजराण्युताय आद्यमनीयं समर्प्य वस्त्राभरणविवेकन्दपुष्प अर्चनन्त्य पुष्पैः सम्पूज्य ॐ वरुणाय नमः तदेदसे नमः स्वरूपिणे नमः अवान्तदये नमः जलादिपदये नमः चित्तराजा नमः वासवस्त्राय नमः पश्चिमादिपदये ॐ वर्णमूर्धये नमः पुष्पमालिकां समर्पयति पुण्यागमाचेष्ये ओं वाच्यता ओं अपः शिवापस्सन्तो दन्ताः सुगन्तापान्तो स्मसः सोमनस्यमस्तु ओं अक्षराम् अर्थान्तार्यस्तु मन्वागार्यः स्वस्तिमन्वागार्यस्तु भगधेयम् अस्तु यदायं विश्वे देवाः श्लोकोत्तवा चक्रधरिमा तर्मामा किं श्रीर्मधुमवै देवेभ्यः वाचमुत्यासन्तु श्रेण्याः मनस्वेः पिस्तमः ओम अस्सनात्रीयता समानस्तः ऋषिरन्तवन्तः प्रसन्नास्मः शान्तिः अस्तु पुष्टिः अस्तु वृद्धिः अस्तु वृद्धिः अस्तु अविघ्नम् अस्तु आयुष्यम् अस्तु आरोग्यम् अस्तु धनधान्यसमृद्धिः अस्तु ब्राह्मणेभ्यः शुभम् भवतु आटवरकलक्षणम् अस्तु उपरेगमे विघ्नम् अस्तु परोक्षाभिवृद्धिः अस्तु सर्वासम्पदः सन्तु सर्वशोभनम् अस्तु पुण्याकालो वाच्यताम् यत्पुण्यं नक्षत्रम् स्वामिकम् यदा सूर्योदेति अनक्षत्रं वेदितने पश्चेतेत् आरीषीय पुण्याः एव कुरुते पुण्याः भवन्तः ओ पुण्याकम् सुस्थिन इन्द्रो वृद्धस्रवाः सुस्थिनः पूषा विश्ववेदाः सुस्थिनस्ताचलक्ष्मीः स्वस्ति भवन्तो भ्रवन्तो कर्मविद्यतां वृद्धिसमर्थिः अस्तु पुण्याकं समर्थिः अस्तु श्रीमहादेवप्रियां श्रीवर्णप्रियासः शिवाय देवदेवाय मगादेवाय वादिने उग्राय स्थानवे नित्यं हराय उग्राय ते नमः परमेशाय सिद्धाय सर्वसिद्धिप्रदायिने त्र्यम्बकं नगेशाय अधिशान्ताय ते नमः ओंकारबिन्दुसंयुक्त नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओंकाराय नमः अनन्दृहजो देवा ननन्द्यब्जरसाङ्गनाः अराणमन्ति देवेशं नकाराय नमो नमः महादेवं महात्मानं मकाध्यानपरायणं महापापकरं देवं मकाराय नमो नमः शिवं शान्तं जगन्नाथं लोकानुग्रहकारकं शिवमेकवरं नित्यं शिकाराय नमो नमः वागनं प्रकपोयस्य वासुकी गण्डभूषणं वामे शक्तिधरं देवं बखाराय नमो नमः यत्र यत्र स्थितो देव सर्वव्यापनगेश्वरः यो गुरु सर्वदेवानां बखाराय नमो नमः गङ्गे यमुने चैव गोदावरी सरस्वती नर्मदाजलसन्निधिं गुरुं प्रार्थ्य मध्ये गङ्गाजलधरी च यमुनाः गोदावरी नर्मदा कृष्णा भीमवती च फल्गुसरजू श्रीगण्डकी गोमती कावेरी कपिला प्रजात सरजोः वेदावती ज्ञातयः नद्य श्रीकरपादपङ्कजपमा कुर्वन्तु मा मङ्गलम् नमो नगरवाहनाय पासगस्ताय ते नमः नमः चेतसे पुष्यं वर्णाय नमो नमः
राजश्चित्यं विमानस्थुपस्थिते राजाचित्यं वहं वक्ष्येत्याह गगप्रणेदर्पगशत्यराधः नघेमान्त्रिमुदवदन्नः गगप्रणोदनिकोटिरश्वैः गगप्रणरगमिर्वन्दस्याम उदेथानं दघमन्दस्याम उदप्रवित्त उदमध्ये अन्नाः उद्बोधितामघवन् सूर्यस्य भजन्देवानाघं समूस्याम भगयेव भगवागमस्तु देवाः देनवयं भगवन्दस्य नमः तन्त्वावय सर्वयुज्यो भवेत् क्षमोवह पुरयेदाववेह समद्वरायोषशोणमन्त तदिक्रावेवश्चदेवकाल अर्वाचीनं पशुमिदं वदन्नः वदमिवास्वावादिन आवहन्तु अश्वापतिर्गोमतिर्नौषासः वीरपतिशतमुक्षन्तु भद्राः कृतन्तु हानाविषरवीनाः यूयं पादसुस्तुतिशताः ॐ शमः ॐ भद्रं कर्णं विश्वमितामन्तुलाः भद्रं पश्येमात्सप्रतिदत्ताः स्थिरैरङ्गैः पृष्ठवादं सुस्तमभिः गृहेम देवहितं दशायुः स्वस्ति नेत्रो वृत्तस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नः कामवृक्षन्तु स्वस्ति नो तस्कर्तुर्वृत्ताः ॐ ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तमसि त्वमेव केवलं भक्तापि त्वमेव केवलं दत्तापि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मानं नित्यं तस्मिन् सत्यं तस्मिन् अवतुर्मा अववक्तारम् अवश्वदारम् अवदातारम् अवदातारम् भवानं च नमो शिष्यम् अवपुरस्ताद् अवदक्षिणात्ताद् अवपश्चात्तादवोहोतरात्ताद् अवचोद्वात्ताद् अवाधरात्ताद् सर्वतो मां पाहि पाहि समन्ताद् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दं यस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दं तं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयो सर्वं विदितं तत्त्वोपजायते सर्वं जगदिदं तत्त्वत्तिष्ठति सर्वं जगदिदं तुल्यजनेश्वरी सर्वं जगदिदं तजोत्पत्ति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वा परिमिता पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे शिरोहि नित्यं त्वं सक्षित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमाः स्त्वं ब्रह्मबोधस्त्वम् गणातिं पूर्वमुच्चार्य वर्णातीं तदनन्तरम् अनुस्वार्थपराख्यं तुलसितं तथा कालेन बद्धम् एतत्तममनुस्वरूपं गदारपूर्वरूपम् अगारो मध्यमरूपम् अनुस्वार्थान्त्यरूपम् बिन्दुरुत्तररूपम् आदस्कन्दानं सन्धिदा सन्तिः शैषा गणेशविद्या निजर्गायत्री चन्तः श्रीमहागणपतिर्देवता ॐ गणपतये नमः एकदन्ताविद्मके वक्रतुण्डाधीमहि तन्नो दन्तिप्रचोदयात् एकदन्तं चतुर्हस्तं विभ्रां पादमङ्गुलम् अभयं वरदं हस्ते प्रदानं मूषिकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगङ्गायुक्तान्तं रक्तपुष्पैः सुपूजितं भक्तां कन्दिनं देवं जगत्कारणमक्षम् आविर्भूदन्यसृष्ट्यायो हृदेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगीः योगिनां परः ॐ नमो राजपदये नमो गणपतये नमः प्रमदपदये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवशुराय श्रीवरदमूर्धते नमो नमः एकदतगर्वशिरोयो दीप्तेशं ब्रह्मभूजाय कल्पते सर्वविघ्नैर्नबाध्यते स पञ्चमहापावकोपपालकार्थमुच्यते शायमतीयानो दिवसकृतं पापं नाशयति प्रातरतीयानो रात्रकृतं पापं नाशयति
सहजं प्राणप्रयन्द्यानो पापो भवति धर्मार्थकाम्यमोक्षं च विञ्चति इदमधर्वशीलमशिष्यायते यो यदि मोकाहात्याश्यति सवापीयान् भवति सदस्रा वर्तनाद्यं कामादीते तन्दमेन शासयेत् अनेन गणपतिमभिषिञ्चति शवाग्नि भवति सतुर्त्या मनस्सं जगति स विद्यावान् भवति इत्यधर्मः ब्रह्माद्याचरणं विद्यात् न विवेदि कचाचनेति यो दुर्वाङ्गुरैः रजति सवैरवनोपमो भवति यो लाजैः रजति स यशोवान् भवति यो मोदकचकर्षणेन यजति जवामृतपर्मवाप्नोति यस्समर्गर्यजति स सर्वं लभते स सर्वं लभते अष्टो ब्राह्मणा संयुक्तनादित्वा सूर्यवच्चस्वी भवति सूर्यग्रहे भात्या यदिवा सन्निधो वा चत्वा सिद्धमन्त्र भवति महाविघ्नाः प्रमुच्यते महादोषाः प्रमुच्यते महापापाः प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति एवं वेद इत्युपनिषत् भद्रं कर्णैः शृणुयाम देवाः भद्रं पश्येमाच्च दुर्यजत्राः स्त्रीरङ्गैः प्रोक्तभागं सस्तनोभिः विषयमदेवकितं जलादिको स्वस्ति नियन्त्रो वृद्धश्रवाः स्वस्ति न पूषाश्च स्वस्ति नो मृगस्य ओं शान्ति समर्पयतु वै नैवेद्याय पूर्वस्व